नमस्कार मित्राणि शुभसन्ध्या। तो अद्य पुनश्च वयं संस्कृतसाहित्यस्य केचन प्रमुखान् प्रश्नान् आलोचनां कुर्मः। ओएसएसटीटी सन्दर्भे ये खलु सिद्धतां कुर्वन्ति तेषां कृते तु बहु महत्त्वपूर्णं भवति। यतोहि एते प्रश्नाः पूर्वम् ओएसएसटीटी मध्ये आसन्। अतः प्रारम्भं कुर्मः। अद्य वयं 2019 पुनश्च 2021 एतयोः वर्षयोः प्रश्नान् एव अत्र चर्चां कुर्मः एव। तत्र ये खलु प्रश्नः संस्कृतसाहित्यसन्दर्भे आसन् तान् प्रश्नान् अत्र चर्चां कुर्मः। यदि भवन्तः एतावत्पर्यन्तम् अत्र नूतनाः सन्ति भवन्तः सब्स्क्रैब् इत्यादिकं कर्तुम् अर्हन्ति। तेन सह अपि भवन्तः अत्र यदि संस्कृतशिक्षकनियुक्तिसम्पर्के सूचनाः प्राप्तुम् इच्छन्ति तर्हि इन्स्टाग्राम् मध्ये अनुकरणं कर्तुम् अर्हन्ति। सम्पूर्ण उत्कले भवतु अथवा उत्कलात् बहिः यत्र कुत्रापि संस्कृतशिक्षकनियुक्तिसम्पर्के सूचना आगच्छति अहं तस्य सूचनाम् अत्र इन्स्टाग्राम् मध्ये अप्लोड् करोमि। पुनश्च यदि भवन्तः PDF इत्यादिकं नाम ग्रहीतुम् इच्छन्ति तर्हि भवन्तः टेलिग्राम् मध्ये प्रविशन्तु। टेलिग्राम् तः भवन्तः PDF आदिकं प्राप्स्यन्ति एव। तर्हि प्रारम्भं कुर्मः। एते प्रश्नाः प्रारम्भिकसमये ये सन्ति ते प्रश्नाः 2019 तम वर्षे आसन्। पश्यन्तु, प्रथमः प्रश्नः अस्ति उरुभङ्गः। उरुभङ्गः केन विरचितम्? यदि पश्यामः चेत् उरुभङ्ग रचना भवति भासस्य एव। अहं विगत वीडियो मध्ये अपि उक्तवान् भासस्य 13 नाटकानि सन्ति। भासस्य कति नाटकानि सन्ति? 13 नाटकानि। बाणभट्टस्य नाटकत्रयं, भवभूतिनापि नाटकत्रयं, कालिदासस्य सप्त नाटकानि कालिदासस्य नाम प्रमुखानि वर्तन्ते एव। तदेव भासस्य नाटकसङ्ख्या भवति 13। तेषु 13 नाटकेषु उरुभङ्ग एकं नाटकं भवति। एकवारं चर्चां कुर्मः चेत् तत्र किं भवति? 13 नाटकेषु रामायणसन्दर्भात् नाटकद्वयं, पुनः महाभारतसन्दर्भात् भवति, उदयनसन्दर्भात् नाटकद्वयम्, एकं भवति प्रतिज्ञयोगन्धनारायणः, द्वितीयं नाटकं भवति स्वप्नवासवदतम् इति। पुनश्च कथासन्दर्भात् अपि नाटकद्वयं भवति। एकं भवति चारुदत्तं, दरिद्रचारुदत्तं। अतः वक्तुं शक्नुमः एव एवं प्रकारेण किं भासस्य 13 नाटकानि प्रसिद्धानि सन्ति इति। कालिदासस्य 7 नाटकानि सन्ति। संक्षेपेण एव वदामि। यथा कालिदासस्य प्रारम्भिकसमये महाकाव्यद्वयम्, एकं भवति कुमारसम्भवं, द्वितीयं पुनश्च भवति रघुवंशम् इति। इतोपि नाटकत्रयं रूपकत्रयम् इति अपि जनाः वदन्ति। एकं भवति मालविकाग्निमित्रं, पुनश्च विक्रम उर्वशीयं, तदुपरान्तं भवति अभिज्ञानशाकुन्तलम्। तदेव पुनश्च इतोपि खण्डकाव्यं द्वयं भवति। एकं भवति मेघदूतं, पुनश्च भवति ऋतुसंहारम् इति। प्रथमं काव्यं कदाचित् प्रश्नं भवति, कालिदासस्य प्रथमकृतिका अस्ति, प्रथमकृतिः भवति ऋतुसंहारः इति। प्रथमं नाटकं भवति एव प्रथमं महाकाव्यं भवति कुमारसम्भवम्। अस्तु, अधिकं चर्चां न कुर्मः। भवभूतिनापि अस्ति। भवभूतिनापि कृतित्रयं भवति। कालिदासस्य सम्पर्के अन्य कस्मिंश्चित् सत्रे एव चर्चां कुर्मः। भवभूतिनापि कृतित्रयम्, एकं प्रारम्भिकसमये भवति मालतीमाधवं, पुनश्च भवति उत्तररामचरितं, पुनश्च महावीरचरितम्। एवं प्रकारेण भवभूतिना कृतित्रयं। तस्य प्रमुखकृतिः भवति नाम भवभूते कदाचित् प्रश्नं करोति, भवभूते मुख्यकृतिका अस्ति, भवभूते मुख्यकृतिः भवति एव उत्तररामचरितम् इति। भासस्य सम्पर्के तु उक्तवान् एव, भासस्य एव कृतिः अस्ति साक्षात् एव उरुभङ्ग इति। अनन्तरं बाणभट्टस्य अपि कृतित्रयं नाम भवति। एकं भवति हर्षचरितं, चण्डीशतकं, पुनश्च अन्यमेकमस्ति कादम्बरी। एवं प्रकारेण तस्य कृतित्रयं भवति एव। कादम्बरी, पुनश्च हर्षचरितं, चण्डीशतकम्। एवं प्रकारेण बाणभट्टस्य अपि कृतित्रयमेव भवति एव। परवर्ति प्रश्नं पश्यन्तु। अस्तिपदेन आरब्धं काव्यं किम्? अस्तिपदेन इति मङ्गलाचरणस्य एव प्रश्नः भवति। अस्तिपदेन कस्य काव्यस्य आरम्भः भवति? ऋतुसंहारः, नैषधीयचरितं, रघुवंशं, कुमारसम्भवम्। पश्यामः चेत् कालिदासस्य 7 कृतिषु एव नाम किं 7 ये कृतयः सन्ति तेषु एव एतदेव किं गृहीतं भवति अस्ति इति पदं। 7 कृतिषु ऋतुसंहारः भवति, रघुवंशं भवति, कुमारसम्भवं भवति, अतः नैषधीयचरितं न भवति एव। अस्तु, अग्रे इतोपि पश्यन्तु। कालिदासस्य कृतीनां विषये तु पूर्वमेव उक्तवान्, अतः अधिकां चर्चां न करोमि। तथापि अस्ति इति पदेन प्रारब्धं काव्यं किम् अस्ति एकवारम् एतद् द्रष्टव्यम् अस्ति एव। पश्यन्तु। अस्ति कश्चित् वाग्विशेषः। एतत् पदत्रयम् आधारीकृत्य कालिदासेन स्वस्य कलाकृतिं प्रारब्धवान् एव। तर्हि अस्ति इति पदेन प्रारब्धं काव्यम् अथवा आरम्भं काव्यं किं भवति नाम कुमारसम्भवः इति। कुमारसम्भवस्य मङ्गलाचरणं किम् अस्ति?
अस्ति उत्तराश्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। एतत् किम् अस्ति, कुमारसम्भवस्य एव मङ्गलाचरणं भवति। अस्ति उत्तरास्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः इति। तद्वदेव मेघदूतस्य यत् पदं भवति तद् भवति कश्चित् इति। कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः सापेन अस्तं गमितमहिमा वर्षभोग्येन भर्तुः। तद्वदेव एतदपि स्मरणे स्थापयन्तु, रघुवंशं महाकाव्यम् अस्ति। कुमारसम्भवस्य नाम प्रथममहाकाव्यं भवति कुमारसम्भवः। कुमारसम्भवस्य आरम्भम् अस्ति इति पदेन कुर्वन्ति। तद्वदेव रघुवंशस्यपि आरम्भं कुर्वन्ति। रघुवंशे अपि किं भवति, वाक् इति पदेन आरम्भं भवति। वागार्थविव सम्पृक्तो वागार्थः प्रतिपत्ते जगतः पितरो वन्दे पार्वती परमेश्वरो। अर्थात् वक्तुं शक्नुमः किं, रघुवंशस्यपि प्रारम्भः वाक् इति पदेन भवति। अत्र सम्यक् विकल्पः किम् आसीत्, अस्ति इति पदेन प्रारब्धं काव्यं किम्, अस्ति इति पदेन आरम्भकाव्यं भवति एव कुमारसम्भवम् इति। अत्र संशयः न भवेत् एव कस्यचित्, अस्ति इति पदेन प्रारब्धम् आरम्भकाव्यं किमस्ति, रघुवंश। रघुवंशे समग्र रघुवंशस्य राजानां विषये वर्णनं भवति। तत्र दिलीपसुदक्षिणा एतयोः प्रारम्भिकः समयः भवति। दिलीप पुनश्च सुदक्षिणा एतयोः वने निवासः, धेनुः सेवा, पुनश्च अनन्तरं रघु इत्यस्य जन्म इत्यादि विषये सम्पूर्णरूपेण वर्णनं भवति एव। अस्तु, अधिकं चर्चां न करोमि। रघुवंशे काव्यानां सर्गाणां संख्या अपि कदाचित् प्रश्नं करोति, 9 सर्गाः सन्ति, एतदपि स्मरन्तु एव। परवर्ती प्रश्नः अस्ति, मालतीमाधवम् एकं किम् अस्ति? मालतीमाधवम् एकं किम् अस्ति? नाटकं, व्यायोगः, भाणः, प्रकरणं। मालतीमाधवम् एकं किम् अस्ति? कदाचित् प्रश्नः पृच्छति एव। मालतीमाधवम् एकं किम् अस्ति? नाटकम् अस्ति अथवा व्यायोगः अस्ति, भाणः अस्ति वा प्रकरणम् अस्ति? पश्यामः चेत् तत्र समुचितविकल्पः भवति। मालतीमाधवम् एकं किं भवति? प्रकरणं भवति। अत्र 10 प्रकरणानि सन्ति मालतीमाधवे। अतः वक्तुं शक्नोमि मालतीमाधवम् एकं किम् अस्ति? प्रकरणम् अस्ति। कदाचित् प्रश्ने एतदपि भवति, मालतीमाधवं कस्य कृति इति? अत्र सम्यक् विकल्पः किं भवति? प्रकरणं तु ज्ञातवन्तः, मालतीमाधवस्य रचनाकारः भवति एव भवभूतिः इति। केषुचित् स्थानेषु अपि संशयः किं भवति, मालतीमाधवम् एकम् अस्ति, पुनश्च मालविका अग्निमित्रम् इति। मालविका अग्निमित्रं भवति कालिदासस्य कृति, मालतीमाधवं भवति भवभूते कृति। अतः कदाचित् अहं पूर्वमपि मन्ये एवम् उक्तवान् इति चिन्तयामि, मालतीमाधवम् इति कालिदासस्य कृति, किन्तु क्षम्यतां, तत्र भिन्नं भवति। विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलं, मालविका अग्निमित्रम्, एतानि सर्वाणि नाटकानि भवन्ति कालिदासस्य। मालतीमाधवं, महावीरचरितम्, उत्तररामचरितम्, एतत् त्रयं भवति भवभूते कृति। अतः सम्यक् विकल्पः अत्र किम् अस्ति? मालतीमाधवं कस्य कृति? भवभूते कृति भवति। एतत् पुनश्च एकं प्रकरणं भवति। अत्र प्रकरणानां संख्या भवति 10 इति। परवर्ती समये पश्यन्तु, दण्डीनः किम् अस्ति? प्रसिद्धिदण्डी किमर्थमस्ति? उपमानिमित्तम्, अर्थगौरवनिमित्तम्, उपमा इत्युक्ते तुलना, श्लेषमय प्रबन्धार्थम् अथवा पदलालित्यार्थं। पश्यामः चेत् तत्र समुचितविकल्पः किं भवति? दण्डीनः पदलालित्यमे प्रमुखं भवति। एकं वाक्यम् अस्ति प्रसिद्धं, तदेव श्लोकं पुनश्च श्रावयामि। उपमा कालिदासस्य भारवे अर्थगौरवं, दण्डीनः पदलालित्यं, माघे सन्ति त्रयो गुणा। अर्थात् उपमा कालिदासस्य कृतीनां विषये वदामि। कालिदासस्य 7 कृतयः सन्ति इति। उपमा कालिदासस्य भारवे अर्थगौरवं, दण्डीनः पदलालित्यं। दण्डीनः अस्ति, दण्डीनः कृति भवति कृतित्रयं भवति दण्डीनः। एतत् स्मरणे स्थापनीयम् अस्माकं। दण्डीनः, कदाचित् प्रश्नः आगच्छति, दण्डीनः कति कृतयः प्रसिद्धाः सन्ति, कति प्रबन्धाः प्रसिद्धाः सन्ति? तत्र भवति उत्तरं नाम त्रयम् इति। एकं भवति दशकुमारचरितं, पुनश्च तदनन्तरम् आगच्छति एव काव्यादर्शः इति। एतदपि तस्य कृतिः एकं भवति, महान् कृतिः भवति। पुनश्च भवति माघस्य, माघे सन्ति त्रयगुणाः। एते त्रयगुणाः कस्य समीधे अस्ति? माघस्य समीधे अस्ति। माघस्य कृतिः अपि शिशुपालबद्धम् अस्ति। तस्मिन् विषये अग्रे चर्चां कुर्मः एव, अधिकं चर्चां न कुर्मः। दण्डी सन्दर्भात् प्रश्नं पश्यन् 2016 पुनश्च 2018 तम वर्षे आसीत् एव। कादम्बरी एका का, कथा, आख्यायिका, चम्पू, काव्यं। कादम्बरी एका का अस्ति? किम् अस्ति? किं भवति? कथा भवति अथवा आख्यायिका भवति, चम्पू भवति अथवा काव्यं भवति। कादम्बरी सन्दर्भात् प्रश्नः आसीत् एव 2016 तम वर्षे, भवन्तः द्रष्टुम् अर्हन्ति एव। अत्र कादम्बरी एकं काव्यं भवति, गद्यकाव्यं भवति। कादम्बरी बाणभट्टस्य रचना भवति। बाणभट्टेन रचितं त्रिषु नाम तस्य कृतिषु, त्रिषु कृतिषु तस्य एका कृतिः भवति एव कादम्बरी।
एकं भवति तत्र हर्षचरितं, पुनश्च भवति चण्डीशतकम्, अन्ते आगच्छति कादम्बरी। एवं प्रकारेण कादम्बरी तस्य अ असम्पूर्णकृति इति वक्तुमपि शक्नुमः एव। सम्पूर्णं स कादम्बरी न लिखितवान्। तस्य पुत्रः एव तद् काव्यमेव समाप्तं कृतवान्। तथापि कादम्बरी तस्य एव कृतिः इति सर्वेषां मतं भवति एव। अग्रे पश्यामः, शृङ्गारशतकस्य प्रणेता कः? 2016 तम वर्षे अपि आसीत् प्रश्नः। श्रीहर्षः, भर्तृहरिः, जयदेवः, त्रिविक्रमभट्टः। पश्यामः चेत् तत्र समुचितविकल्पः भवति शृङ्गारशतकस्य प्रणेता भवति भर्तृहरिः इति। भर्तृहरेः प्रसिद्धं चतुष्टयं भवति। एकं प्रारम्भिकसमये भवति वाक्यपद्यम् इति व्याकरणशास्त्रस्य महान् कृतिः भवति। अनन्तरम् इतोपि तत्र किं भवति शतकत्रयं। प्रारम्भिकसमये किं भवति नीतिशतकं, द्वितीये भवति शृङ्गारशतकं, तृतीये भवति वैराग्यशतकम्। एतत् कृतित्रयं तस्य महान् भवति। अतः वक्तुं शक्नुमः भर्तृहरिः विरचितं कानि कानि प्रसिद्धानि सन्ति इत्युक्ते भर्तृहरिः भवति एव शृङ्गारशतकं, वैराग्यशतकं, क्षम्यतां नीतिशतकम्। एवं प्रकारेण शतकत्रयं, पुनश्च व्याकरणार्थमपि वाक्यपद्यम् अपि तस्यापि महत् कृतिः भवति एव। तद्वदेव अग्रे अपि पश्यन्तु श्रीहर्षस्य यद्यपि नवकृतयः सन्ति, एतत् स्मरन्तु, श्रीहर्षस्य नवकृतयः सन्ति, तथापि तेषु नवकृतिषु नैषधीयचरितं तस्य एव कश्चन महान् कृतिः भवति। जयदेवस्य तु वयं जानीमः उत्कलीयकविः भवति, पद्मावतेः पतिः अपि अस्ति। जयदेवस्य कृतिः भवति गीतगोविन्दम् इति, त्रिविक्रमभट्टस्य चम्पूकाव्यमेव, नलचम्पू एव तस्य कृतिः भवति एव। अतः एतावत् भवतां स्पष्टतां जातमेव। सर्वेषां कृतीनां विषये सामान्यरूपेण अपि अहं प्रत्येकस्मिन् पदे एव प्रत्येकस्मिन् प्रश्ने अहं सर्वेषां कृतीनां विषये संक्षेपेण एव वदामि, यतोहि अग्रे कुत्रापि भवतां समस्या न भवेत् इति। परवर्ती प्रश्नः अस्ति, पश्यन्तु, जयदेवस्य गीतागोविन्दसर्गाः। जयदेवं तु वयं जानीमः एव, अस्माकम् उत्कलीयः कविः भवति। तस्य जयदेवस्य गीतागोविन्दे कति सर्गाः सन्ति? गीतगोविन्दम् इति गीतगोविन्दम् आगच्छति कदाचित् मम मुखात्, क्षम्यतां, गीतगोविन्दम् इति भवति। अहं बहुवारं नाम श्रुतवान्, बहूनां मतम् अपि भवति, अहं गीतगोविन्दस्थाने गीतागोविन्दम् इति वदामि। क्षम्यतां, गीतगोविन्दं। जयदेवस्य गीतगोविन्दे सर्गाणां संख्या का भवति? जयदेवस्य गीतगोविन्दे सर्गाणां संख्या भवति 12 इति। 12 सर्गाः भवन्ति जयदेवस्य गीतगोविन्दे एव। परवर्ती प्रश्नं प्रति गच्छामः। त्रिविक्रमभट्टस्य कृतिका नलचम्पू, भारतचम्पू, यशस्तिलकचम्पू, चम्पूरामायणम्। पश्यामः चेत् तत्र समुचीनविकल्पं किं भवति? त्रिविक्रमभट्टस्य कृतिः यदि वयं पश्यामः, तत्र महान् कृतिः भवति त्रिविक्रमभट्टस्य नलचम्पू इति। त्रिविक्रमभट्टस्य कृति का भवति इत्युक्ते नलचम्पू एव तस्य कृतिः अस्ति। परवर्ती प्रश्नं प्रति गच्छामः। श्रीहर्षस्य काव्यस्य नायिका दमयन्ती कन्या भवति। श्रीहर्षस्य कृतीनां विषये अधिकं चर्चां न कुर्मः। पूर्वम् उक्तवान्, तस्य श्रीहर्षस्य काव्यस्य नायिका या दमयन्ती अस्ति, दमयन्ती भवति, सा कस्य कन्या भवति? नायिका दमयन्ती कन्या कस्या भवति? विदर्भस्य, निषधस्य, कौशलस्य, अङ्गस्य। पश्यामः चेत् तत्र समुचितविकल्पं किं भवति? दमयन्ती कन्या भवति विदर्भस्य कन्या भवति एव दमयन्ती। परवर्ती प्रश्नं पश्यन्तु। दण्डिनः प्रबन्धानां संख्या किम् अस्ति? 3, 5, 4, 6। पश्यामः चेत् तत्र समुचितविकल्पं किं भवति? दण्डिनः 3 प्रबन्धः प्रसिद्धं भवति। प्रारम्भिकसमये भवति दशकुमारचरितं, पुनश्च काव्यादर्शः, अन्तिमं भवति अवन्तिसुन्दरी कथा। इत्युक्ते दण्डिनः कृतित्रयं प्रारम्भिकसमये किं भवति? दशकुमारचरितं, स्मरणे स्थापयन्तु, दशकुमारचरितं, द्वितीयं भवति काव्यादर्शः, अनन्तरं भवति अवन्तिसुन्दरी कथा इति। एवं प्रकारेण तस्य कृतित्रयम् अर्थात् प्रबन्धत्रयं प्रसिद्धं भवति एव। एते प्रश्नाः आसन् मित्राणि अस्माकं 2019 तमवर्षस्य ये प्रश्नाः आसन्। इदानीं 2021 तमवर्षे यत् OSSTT परीक्षा सञ्जाता, तस्याः परीक्षायाः प्रश्नान् इदानीं पश्यामः एव। प्रथमप्रश्नः अस्ति, वैराग्यशतकस्य कविः कः? वैराग्यशतकं तु भवन्तः जानन्ति। वैराग्यशतकं भवति क्षम्यतां, भर्तृहरेः एव कृतिः भवति। भर्तृहरेः भवति किम् एषा कृतिः भवति वैराग्यशतकं। वैराग्यशतकस्य कविः भवति भर्तृहरिः। इतोपि अत्र तस्य तिस्रः कृतयः सन्ति, यथा नीतिशतकं, वैराग्यशतकं, शृङ्गारशतकम्। एतत् शतकत्रयं, सर्वेषु शतकेषु 100 श्लोकाः सन्ति।
भर्तृहरे शतकत्रयम् इति विषये नीतिशतकविषये अहं स्वतन्त्रं भिडियम् अपि निर्मितवान्, तदपि भवन्तः द्रष्टुम् अर्हन्ति। पुनश्च इतोपि किं तत्र भवति, तस्य इतोपि एकं कृतिः भवति व्याकरणक्षेत्रे वाक्यपद्यम् इति। अनन्तरं भवभूति इति अस्ति, भवभूते इत्यादि भवन्तः द्रष्टुम् अर्हन्ति। भवभूते अपि कृतित्रयं भवति। एकं भवति उत्तररामचरितं, प्रारम्भिकसमये स्मरणे स्थापयन्तु। द्वितीयं भवति महावीरचरितं, पुनश्च अनन्तरं भवति मालतिमाधवम् इति। एवं प्रकारेण तस्य किं भवति, इतोपि नाम तस्य कृतित्रयं भवति। भवभूते कृतित्रयं भवति इत्युक्ते उत्तररामचरितं, महावीरचरितं, पुनश्च मालतिमाधवम् इति। तद्वदेव एतद् भवति श्रीहर्षस्यापि किं भवति, नवकृतयः सन्ति एतस्मिन् विषये, तस्य अधिककृतयः सन्ति, नवकृतयः सन्ति। नवकृतिषु किं भवति, तस्य प्रसिद्धा या कृतिः भवति सा कृतिः वर्तते अस्माकं नैषधीयचरितम् इति। क्षम्यतां, महाभारतसन्दर्भे भवति एव। नलदमयन्ती एतयोः एव विषये वर्णनं तत्र भवति। अनन्तरम् अस्ति माघः इति। माघस्य तु वयं जानीमः एव, पञ्चमहाकाव्येषु अपि आगच्छति, शिशुपालवद्धम् इति तदेव वर्तते एव। अग्रे पश्यामः परवर्ती प्रश्नं प्रति। बाणभट्टस्य कादम्बरी एका का भवति? कथा, चम्पू, बिरुदम्, आख्यायिका। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, बाणभट्टस्य कादम्बरी या अस्ति सा भवति एका आख्यायिका इति। बाणभट्टस्य कादम्बरी भवति एका आख्यायिका। परवर्ती प्रश्नं पश्यन्तु। कालिदासस्य महाकाव्यानां संख्या का भवति? कालिदासस्य यदि कालिदासकृतीन् एकवारं भवन्तः पश्यन्ति, तत्र सप्तकृतयः सन्ति। सप्तकृतिषु तस्य महाकाव्यानां संख्या भवति 2। एकमस्ति रघुवंशं, द्वितीयं भवति कुमारसम्भवम् इति। रघुवंशविषये तु भवन्तः अवगच्छन्ति। कुमारसम्भवम् इत्युक्ते कार्तिकेयस्य जन्मः, पुनश्च शिवपार्वत्योः विवाहः इत्यादि विषये तत्र वर्णनं भवति। हिमालयपर्वतस्य विषये अपि हिमालयपर्वतात् एव आरम्भः भवति मङ्गलाचरणम्। अतः कालिदासस्य महाकाव्यानां संख्या भवति 2, तस्य कृतीनां संख्या भवति 7। पूर्वं बहुवारम् उक्तवान् एव कालिदासस्य कृतीनां विषये, अतः पुनः चर्चाम् अत्र न करोमि। भासस्य कृतयः 10, 11, 12, 13। भासस्य 13 एव नाटकानि प्रसिद्धानि सन्ति। तत्तु भवन्तः अवगच्छन्ति एव, भासस्य कति नाटकानि इत्युक्ते 13 नाटकानि। अत्र सम्यक् विकल्पः 13 भवति एव। एकवारं 13 नाटकानां कानि तानि 13 नाटकानि तानि एकवारम् अहं वदामि, स्मरणे स्थापयन्तु अथवा आवश्यकस्थानं तदपि लिखन्तु। 13 नाटकान् अहम् अत्र वदामि, एकमेकं स्मारयन्तु, लिखन्तु अपि। रामायणसन्दर्भात् नाटकद्वयम्, एकं भवति अभिषेकनाटकं, द्वितीयं भवति प्रतिमनाटकम्। अभिषेकनाटकम् इत्युक्ते रामचन्द्रस्य अभिषेकविषये अत्र वर्णनं भवति। प्रतिमनाटकम् इत्युक्ते दशरथस्य मृत्युः परं या घटना भवति तां विषयम् अत्र वर्णनं भवति एव। परवर्ती समये महाभारतसन्दर्भात् 7 नाटकानि सन्ति। एकं भवति मध्यमव्यायोगः, दूतकाव्यं, कर्णधारः, दूतो घटोत्कचः, पुनश्च पञ्चरात्रम्, उरुभङ्गः, अनन्तरं भवति बालचरितम्। एवं प्रकारेण तत्र महाभारतसन्दर्भात् 7 नाटकानि सन्ति। पुनश्च उदयनसन्दर्भात् नाटकद्वयम्, एकं भवति प्रतिज्ञयोगन्धनारायण, अनन्तरं भवति स्वप्नवासवदतम् इति। पुनश्च कथामूलकात् अपि नाटकद्वयं प्रसिद्धं भवति। एकं भवति अभिमारकम्, अनन्तरं भवति चारुदत्तम् इति, दरिद्रचारुदत्तम् इति प्रसिद्धं भवति। एवं प्रकारेण भासस्य 13 नाटकानि सन्ति। तस्मिन् विषये अपि अहम् एकं स्वतन्त्रं वीडियो अपि निर्मितवान्। भासस्य नाटकानां सम्पर्के सर्वेषां नाटकानामपि संक्षिप्तपरिचयमपि तत्र वर्तते, भवन्तः तदपि द्रष्टुम् अर्हन्ति एव। परवर्ती प्रश्नः अस्ति, मालतिमाधवं कस्य कृति भवति? कालिदासस्य, भासस्य, भवभूते, श्रीहर्षस्य। अत्र सम्यक् उत्तरं भवति, मालतिमाधवं कृति भवति भवभूते इति। बहूनाम् अत्र संशयः भवति। मालतिमाधवं पुनश्च मालविका अग्निमित्रम्, एतत् किं भवति? मालतिमाधवं पुनश्च मालविका अग्निमित्रं प्रायः नाम समानमेव भवति। मालविका अग्निमित्रं किं भवति? कालिदासस्य कृति भवति। द्वितीयम् एतत् किं भवति? मालतिमाधवं कृति भवति भवभूते। अतः बहवः एवं लिखन्ति एव, नाम भवभूते स्थाने कालिदासं स्थापयन्ति। ममापि बहुवारं नाम तथैव नाम अशुद्धता सञ्जाता एव। अस्तु, मालतिमाधवं कस्य कृति भवति? भवभूते कृतित्रयं पुनश्च न वदामि। मालतिमाधवं यदि अनावश्यकं भवति तथापि एकवारं सूचयामि। मालतिमाधवं, द्वितीयं भवति एव उत्तररामचरितं, पुनश्च इतोपि भवति महावीरचरितम्। एवं प्रकारेण तस्य कृतित्रयं प्रसिद्धं भवति एव। नैषधकाव्यस्य कथावस्तुनो आधारग्रन्थः। नैषधीयचरितं भवति श्रीहर्षस्य कृति। नैषधीयचरितं
कस्मात् सन्दर्भात् गृहीतं भवति? रामायणं, महाभारतं, विष्णुपुराणं, भगवत्पुराणं। पश्यामः चेत् तत्र समुचितविकल्पं किं भवति? नैषधीयकाव्यं महाभारतसन्दर्भात् एव महाभारतसन्दर्भात् एव नैषधीयकाव्यस्य एव कथा सङ्गृहीता भवन्ति एव। अस्तु, तस्य नैषधीयचरितस्य रचनाकारः श्रीहर्षस्य कृतिः भवति नभ एव। परवर्ती प्रश्नं पश्यन्तु। नलचम्पुः कृति, नलचम्पु कस्य कृतिः अस्ति? खेमेन्द्रस्य, भोजदेवस्य, त्रिविक्रमभट्टस्य, बाणभट्टस्य। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? नलचम्पु एव कृतिः भवति त्रिविक्रमभट्टस्य। चम्पुक्षेत्रे तस्य नाम महान् योगदानं भवति। नलचम्पु एव तस्य महान् कृतिः भवति एव चम्पुक्षेत्रे। बाणभट्टस्य विषये तु भवन्तः अवगच्छन्ति, बाणभट्टस्य कृतित्रयं, पुनश्च अग्रे न वदामि। भोजदेवस्य तद्वदेव किं भवति? कृतित्रयं भवति। खेमेन्द्रस्य एक कथासाहित्यम् एव प्रसिद्धं भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। गीतगोविन्दस्य प्रणेता कः? रूपगोस्वामी, जीवगोस्वामी, जयदेवः, विश्वनाथः। विश्वनाथः कविराजः, साहित्यदर्पणस्य रचनाकारः, अयं विकल्पः न भवति। सम्यक् विकल्पः अत्र किं भवति? जयदेवः इति। गीतगोविन्दस्य प्रणेता कः? जयदेव एव भवति। अन्तिमं प्रश्नं पश्यन्तु। दण्डिनः प्रबन्धसङ्ख्या 3, 4, 5, 6। सम्यक् विकल्पः अत्र किं भवति? दण्डिनः नाम प्रबन्धानां संख्या भवति 3। पूर्वं बहुवारं चर्चां कृतवान् तस्य कृतीनां विषये, तस्य का कृतयः प्रसिद्धा अस्ति, अतः पुनश्च न वदामि। अन्तिमं प्रश्नं पश्यन्तु। शकुन्तलायाः जननी उर्वशी, रम्भा, मेनका, चित्राङ्गदा। पश्यामः चेत् तत्र समुचित विकल्पं भवति मेनका इति। संक्षेपेण वदामि। अभिज्ञानशाकुन्तलसन्दर्भात् एव अयं प्रश्नः आगच्छति। तत्र प्रथम अङ्के एव अयं विषयः वर्णितं भवति, यदा राजा शकुन्तलायाः विषये एव शकुन्तलायाः सखीद्वयं प्रश्नं करोति, प्रियंवदां पुनश्च अनुसयां। तस्मिन् समये एव सा प्रियंवदाय वदति, शकुन्तलायाः माता भवति एव मेनका, पुनश्च तस्य पिता भवति विश्वामित्रः इति। किन्तु सा परित्यक्ता आसीत्, एतस्मात् कारणात् सः कण्व अथवा काश्यप ऋषेः एव आश्रमे सः निवासं